हरे नमः। हरये नमः। अतः वैराजस्य हरेः पादमूलं यद्वर्तते तदेव पादतलम् इति उक्तम्। एवञ्च अत्र अस्माभिः एवं चिन्तनीयं भवति, भगवतः प्रतिमारूपत्वं ब्रह्माण्डस्य अङ्गीकृतम्। एवञ्च तस्यां प्रतिमायाम् अत्यन्त अधोभागे पातालप्रदेशः वर्तते। एवञ्च ब्रह्माण्डं अंडकोशः यदा भगवतः प्रतिमारूपं भवति तदानीम् अंडकोशस्य अत्यन्त अधोभागे भगवतः पादौ वर्तेते। अतः पादमूलं किं भवति? पादमूलं भगवतः पादमूलं पादतलं। पादमूलं पादमूलं नाम पादतलं। पादतलं किं भवति? पादस्य अधोभागं पातालं पठन्ति। पातालम् इति ज्ञानिनः उपदिशन्ति। उपदिष्टाश्च ते तथा उपासते। देवमयोपदेशं कुर्वन्ति तथा उपासनमपि कुर्वन्ति। एवम् उत्तरत्रापि पठन्ति इत्यस्य उपदिशन्ति इत्यर्थः। हि शब्दः अत्र प्रमाणप्रसिद्धद्योतकः। अनन्तरं पार्ष्णिश्च प्रपदञ्च पार्ष्णिप्रपदे। पार्ष्णिः इत्यस्य अर्थः कः? पादस्य पृष्ठभागः पार्ष्णिः इति उच्यते। एवञ्च प्रपदं नाम पादस्य अग्रभागः प्रपदम् इति उच्यते। एवञ्च पादाग्रं भगवतः पादाग्रं विश्वं सृजति। अतः विश्वसृक् भगवतः पादस्य अग्रभागः एव विश्वं सृजति। तथा सामर्थ्यं वर्तते। अवयवानाम् अवयवनिश्च यद्यपि भेदो नास्ति, भगवान् एव विश्वस्य स्रष्टा वर्तते, परन्तु शास्त्रेषु किमुच्यते? भगवतः पादस्य अग्रभागः विश्वं सृजति इति उक्तम्। अतः अत्र किम् उच्यते? पातालमेतस्य हि पादमूलं पठन्ति। अस्य अर्थः कः? पादमूलं नाम पादतलम्। पादतलं पठन्ति उपदिशन्ति इत्यर्थः। पातालम् उपदिशन्ति। उपदेशानन्तरं किं कुर्वन्ति? उपदिष्टाश्च ते तथा उपासते। एवं चक्षुषी निमील्य ते मनसि एव ब्रह्माण्डम् उपकल्प्य तत्र ब्रह्माण्डं भगवतः प्रतिमारूपम् इति मनसि चिन्तयित्वा अत्यंत अधोभागे भगवतः पादमूलं वर्तते, पादतलं वर्तते। एवञ्च पादतलं किं भवति? पाताललोकः भवति इति चक्षुषी निमील्य ते ध्यानं कुर्वन्ति। अन्यान् प्रति उपदिशन्ति च। अन्येषां कृते तत्र पश्यतु, भगवतः पादमूलं पादतलं वर्तते किल, तत्र पादतलम् आश्रित्य पाताललोकः वर्तते इति अन्यान् प्रति उपदिशन्ति। तथैव उच्यते। तथैव तेपि उपासते। अनन्तरं पार्ष्णिश्च प्रपदञ्च पार्ष्णिप्रपदे। पार्ष्णिप्रपदे रसातलम् इत्युक्तम्। पार्ष्णिः इत्यस्य पादस्य पृष्ठभागः, प्रपदं नाम पादस्य अग्रभागः। तत् विश्वं सृजति। अतः विश्वसृक् इत्युच्यते। तस्यैति हेतुगर्भविशेषणं। सुगुल्पौ शोभनौ पर्वविशेषौ। अतः सुगुल्पौ नाम पादस्य पर्वविशेषौ गुल्पः इति उच्यते। पादद्वये सुगुल्पौ। अतः
सुगुल्पौ नाम पर्वविशेषौ इत्यर्थः। महातलं विश्वसृजः सुगुल्फौ तलातलं वै पुरुषस्य जङ्घे। अनन्तरं महापुरुषस्य विष्णोः जङ्घे जङ्घं जङ्घे जङ्घानि इति। अतः जङ्घे द्वितीय द्विवचनं तलातलं तलातलं लोकं लोकः तत्र आश्रितो वर्तते। तथैव जानु जानुनी जानूनि इति शब्दः जानु जानुनी जानूनि इति वर्तते। अतः जानुनी इति उत्तरत्र उच्यते। द्वे जानुनी सुतलं विश्वमूर्तेः ऊरुद्वयं वितलञ्च अतलञ्च महीतलं तज्जगनं महीपते नभस्थलं नाभिसरो गृह्णन्ति इति उक्तम् अत्र। हरे नमः। किं द्वितीयोऽध्यायः प्रथमाध्यायः किल? Ja. प्रथमाध्यायः प्रथम प्रथमाध्यायः। प्रथमाध्याये कः श्लोकः? सप्तविंशति षट्विंशति सप्तविंशतिः सप्तविंशति समीचीनम्। अतः द्वे जानुनी जानुनी इति उच्यते। जानु जानुनी जानूनि इति द्वे जानुनी सुतलं भवति। सुतललोकः द्वे जानुनी समाश्रितः। अनन्तरं विश्वमूर्तेः द्वे जानुनी सुतलं भवति। ऊरुद्वयम् ऊरु इत्यस्य अर्थः कः ज्ञातं किल? थै ऊरु ऊरुद्वयं पुनः वितलञ्च अतलञ्च। वितललोकः अतललोकः कः भवति? भगवतः ऊरुद्वयम् अयं लोकद्वयम् एतद् लोकद्वयम् ऊरुद्वयं समाश्रितं दृश्यते इति उच्यते। अनन्तरं महीतलं तज्जगनं जगनप्रदेशः भगवतः जगनप्रदेशं महीतलम् आश्रितं वर्तते इति उच्यते। अनन्तरं तज्जगनं महीतलं वितलञ्चातलञ्च महीतलं तज्जगनं। महीतलं नाम किं? महीतलं नाम भूलोकः। भूलोकः कुत्र वर्तते? प्रतिमास्थाने मध्य जगनभागे भूलोकः वर्तते। एवञ्च अनन्तरं नभस्थलं नाभिसरः भगवतः नाभिप्रदेशः वर्तते किल? नाभिप्रदेशं समाश्रितः कः लोकः? अन्तरिक्षलोकः। अन्तरिक्षलोकः भगवतः नाभिस्थलम् आश्रितो वर्तते। नाभिसरः नभस्थलं गृह्णन्ति इति वर्तते। अनन्तरम् उत्तरत्र किं वक्तव्यम्? ऊरुस्थलं ज्योतिः अनेकमस्य ग्रीवाम् अहर्वदनं वै जनोस्य ततोरराटिं विदुः आदिपुंसः सत्यं तु शीर्षाणि सहस्रशीर्ष्णः एतत् सर्वं वर्तते। अनन्तरं भगवतः उरः प्रदेशः वर्तते किल? उरः प्रदेशः एव स्वर्गलोकः। प्रथमतः ऊर्ध्वभागे भगवतः मध्यभागः यः वर्तते जङ्घप्रदेशः इति उच्यते, तत्र भूलोकः। अनन्तरम् उपरि आगते सति नाभिः उपलभ्यते भगवतः। नाभिप्रदेशः अन्तरिक्षलोकः। ततः उपरि यदि आगच्छति तत् उरप्रदेशः, अर्थात्
वक्षस्थलं भवति। वक्षस्थलं वक्षस्थलं किमुच्यते? वक्षस्थलं स्वर्गलोकः भवति। अनन्तरं पुनः ग्रीवा भवति। ग्रीवा ग्रीवा महर्लोकः। महर्लोकः एव भगवतः ग्रीवा भवति। अर्थात् ग्रीवां समाश्रित्य वर्तते महर्लोकः। अनन्तरम् उपरि मुखम् आगच्छति भगवतः। भगवतः मुखम् एव जनलोकः इत्युच्यते। मुखस्य उपरि भागे ललाटप्रदेशः भवति। ललाटप्रदेशः एव तपोलोकः। अनन्तरं भगवतः मस्तकम् आगच्छति। शिरः प्रदेशः, शिरः एव सत्यलोकः। एवम् इन्द्रादिलोकपालाः सन्ति। लोकपालाः सर्वे भगवतः बाहुं समाश्रिताः। भगवतः अनेके बाहवः सन्ति। पश्यामि देवान् तव देवदेहे इति भगवद्गीतायाम् उक्तं किल। अनेकबाहूदरवक्त्रनेत्रं पश्यामि त्वां सर्वतोऽनन्तरूप इति। अतः बाहवः लोकपालाः, लोकपालकाः ये सन्ति ते एव बाहवः। अनन्तरं श्रोत्राभिमानी देवताः सन्ति। भगवतः कर्णः, कर्णौ वर्तेते भगवतः। कर्णौ भगवतः श्रोत्राभिमानी देवताः इत्युच्यन्ते। अनन्तरं शब्दः इति गुणः वर्तते। सः शब्दः श्रोत्रेन्द्रियः। भगवतः श्रोत्रेन्द्रियो नाम शब्दः एव। अनन्तरं नासत्य दस्रुः इति उच्यते। अश्विनी देवताद्वयं वर्तते। अतः अस्माकं घ्राणस्य यत् रन्ध्रद्वयं भासेते तद्रन्ध्रद्वयं भासते, तद्रन्ध्रद्वयं किम्? अश्विनीदेवतौ। अत्र अश्विनीदेवतौ, अश्विनीदेवतानां स्थानं, तस्मात् समुत्पन्नौ उभौ अपि अश्विन्यौ। अनन्तरं गन्धः घ्राणेन्द्रियः भवति। घ्राणेन्द्रियः एव गन्धः इति गुणः भवति। अग्निः वर्तते। भगवतः मुखं यद्उच्यते, मुखम् इति उच्यते वदनं, एतद् मुखप्रदेशम् एतदेव किम्? अग्निः भवति। अनन्तरम् अन्तरिक्ष भगवतः चक्षुंषि वर्तन्ते, अथवा चक्षुः चक्षुषी इति यदि वयं जानीमः तर्हि अन्तरिक्षः इति उच्यते। अनन्तरं सूर्यः वर्तते, सः चक्षुरिन्द्रियः भवति। अनन्तरं अहोरात्रि इति उच्यते अस्माभिः। अहश्च रात्रिश्च अहोरात्री। तत् भगवतः निमेषद्वयम् एतद्वर्तते किल। अक्षिपटलं, द्वौ अक्षिपटलौ स्तः। अक्षिपटलो किम्? अहोरात्री भवतः। अनन्तरं भगवतः भ्रूविलासः वर्तते। अयं भ्रूविलासः ब्रह्मलोकः भवति। अनन्तरं जलं वर्तते, तालुप्रदेशः भगवतः जलम् इति उच्यते। अनन्तरं जिह्वा वर्तते, रसः इति उच्यते। एवञ्च सर्वे गुणाः, सर्वाण्यपि इन्द्रियाणि, सर्वे लोकपालकाः, सर्वे भगवदवयवं समाश्रिताः सन्ति। अतः यदा ज्ञानिनः ब्रह्माण्डं दृष्ट्वा, ब्रह्माण्डं यद्वर्तते तत् भगवतः प्रतिमारूपम् इति प्रकल्प्य तत्र प्रतिमायां यानि अङ्गानि उपलभ्यन्ते अस्माकं देहे यथा अङ्गानि सन्ति तथैव भगवतः देहे अपि प्रतिमारूपे भगवतः देहे अङ्गानि प्रकल्प्य एकैकस्मिन् अङ्गे कः लोकः वर्तते, का वा देवता वर्तते इत्येतत् सर्वम् अत्र उच्यते। द्वे जानुनि सुतलं विश्वमूर्तेः
ऊरुद्वयं वितलश्च वितलञ्च अतलञ्च महीतलं तज्जगनं महीपते नभस्थलं नाभिसरः गृह्णन्ति इति उक्तम्। नभस्थलं नाम अन्तरिक्षं, भुवः लोकं, भूः अस्माकं सन्ध्याकरणे एवमुच्यते भूः भुवः स्वहः महः जनः तपः सत्यम् इति ऊर्ध्वलोकाः उच्यन्ते। अतः भूः नाम भूलोकः, भुवः नाम अन्तरिक्षलोकः, भुवः, स्वहः नाम स्वर्गलोकः, भूः भुवः स्वहः, महः महर्लोकः, अनन्तरं जनः जनलोकः, तपः तपोलोकः, अनन्तरं सत्यं सत्यलोकः। एवम् उपरिभागे सप्तलोकाः सन्ति। इदानीं भूमौ वयं निवसामः, वयम् इदानीं भूमिमध्ये वयं सर्वे तिष्ठामः किल। इदानीम् अत्र भूप्रदेशात् उपरि कः लोकः वर्तते? अन्तरिक्षलोकः। अन्तरिक्षादुपरि कः लोकः वर्तते? स्वर्गलोकः। भूः भुवः स्वहः, अनन्तरं महः जनः तपः सत्यम् इति सप्तलोकाः भूमेः उपरिभागे सप्तलोकाः सन्ति। भूमेः अधोभागे पुनः एते अतल वितल सुतल तलातल रसातल महातल पातालम् इति यदुच्यते तादृशलोकाः भूमेः अधोभागे वर्तन्ते। अतः एतत् सर्वं मनसि आकलय्य अस्माभिः ब्रह्माण्डस्य परिकल्पनं करणीयम्। अंडकोशस्तु अंडकोशः यः वर्तते ब्रह्माण्डकोशः, अयं ब्रह्माण्डकोशः एव भगवतः प्रतिमारूपम् इति अस्माभिः भावना करणीया। प्रतिमारूपे एवञ्च भूलोकः अयं वर्तते, अत्रैव वयं स्मः। भूलोकः भगवतः जङ्गप्रदेशः, जङ्गप्रदेशः भूलोकः भवति। पुनः अधोभागे पादतलं पुनः पाताललोकः भवति। एवं क्रमेण अस्माभिः मनसि एतत् सर्वं परिकल्प्य ज्ञानिनः ध्यानं स्वतः कुर्वन्ति। अन्यान् प्रति एवमेव भगवत्प्रतिमारूपे तत्र अवयवेषु के लोकाः सन्ति इत्यपि ते उपदिशन्ति, एवं कुर्वन्ति इत्युच्यते। ऊरुस्थलं ज्योतिरनीकमस्य एतत् सर्वम् उक्तम्। नाभिसरः, नाभिसरः इति कुतः उच्यते? नाभिः इति वक्तव्यं किल इति चेत् नाभिः सरः इव वर्तते, अतः नाभिसरः इति उच्यते। सरः सरसि सरांसि, सरः नाम सरोवरः, कासारः इत्युच्यते। अतः सरः इव वर्तते, अतः नाभिसरः इति उच्यते। अनन्तरं ऊरुस्थलं विश्वमूर्ते द्वे जानुनी सुतलम् ऊरुद्वयं वितलम् अतलञ्च, अधोभागे वितलम् उपरिभागे अतलम् इति विभागः। जगनं कटितटं कटिप्रदेशः। एतस्मरणं विशेषात् त्वया कार्यम्। एतस्मरणम् इदानीं शुकाचार्यः परीक्षित् राजम् उद्दिश्य एतत् सर्वम् उपदिशति। अतः मध्ये मध्ये हे महीपते इत्युक्तम्। महीपते इति कुतः अत्र उक्तम् इति चेत्, हे राजन्, मया यद्यदुपदिष्टं वर्तते तत् श्रुत्वा अनन्तरं त्वया एवमेव ध्यानं करणीयम् इति सूचनार्थं मध्ये महीपते इति अत्र लिखितं वर्तते। अतः अन्यथा पुनः महीपते इति कुतः? द्वे जानुनी सुतलं विश्वमूर्तेः ऊरुद्वयं वितलञ्च महीतलं तज्जगनं महीपते इति अत्र सम्बोधनं। पुनः हे महीपते इति। एतत् सर्वम् इदानीं त्रिविक्रमः भवान् सर्वं शृणोति, अनन्तरं किं करोति?
अनन्तरं गत्वा निद्रां करोति। अतः मध्ये मध्ये किमुच्यते हे महीपते इत्युक्तं मया यद्यत् श्रुतं किल तत्सर्वं मनसि आकलय्य ब्रह्माण्डस्य प्रतिमारूपत्वं स्वीकृत्य तत्र भगवतः अवयवाः सन्ति इति प्रकल्प्य एकैकस्मिन् अवयवे एकैकः लोकः आश्रितो वर्तते इति सर्वं मनसि ध्यानं करणीयम्। केवलं श्रोतुं नाहम् उपदिशामि इति शुकाचार्यः राजानं प्रतिवदति। अतः मध्ये हे महीपते इति सम्बोधनं ततः उक्तं। हे भवतु उच्यताम् यद्यदावश्यकमस्ति यद्यद् ज्ञातं भवतं तत्सर्वम् उच्यताम् इति नार्थः। अतः सः मध्ये मध्ये हे महीपते ज्ञातं वा एवमेव उत्तरत्र ध्यानं करणीयम् इति वक्तुं सः महीपते इति प्रयोगं करोति। नभस्थलं न विसरो गृह्णन्ति। अनन्तरं नभस्थलं नाम भुवर्लोकः। ज्योतिः अनीकं ज्योतिश्च ज्योतिः अनीकम् इत्यस्य अर्थः कः? चक्रस्थानं स्वर्गलोकः इत्यर्थः। अनीकं नाम चक्रस्थानं, ज्योतिः चक्रस्थानं स्वर्लोकः। महर्लोकः अस्य हरेः ग्रीवा। ग्रीवा एव भगवतः महर्लोकः। जनः इत्यस्य जनलोकः, तपः इत्यस्य तपोलोकः। रराटिम् इति किम् उक्तम् अत्र? रराटिम् इति वर्तते किल। रराटिं नाम ललाटम् इत्यर्थः। ललाटप्रदेशः, एतदेव ललाटप्रदेशः। रराटिं ललाटः रराटिः इति समानार्थकशब्दः। अतः रराटिम् इत्यस्य अर्थः कः? ललाटप्रदेशः इत्यर्थः। ज्ञातं वा? अनन्तरम् इन्द्रादयः लोकपालाः सन्ति। इन्द्रादयः लोकपालाः अस्य बाहवः। दिशः अष्टौ दिशः वर्तन्ते किल। अष्टौ दिशः कर्णौ अर्थात् गोलकस्थानीयौ अत्र अष्टौ दिशः वर्तन्ते। अमुष्य हरेः श्रोत्रम् इन्द्रियं शब्दः। श्रोत्रम् इन्द्रियं शब्दः। अनन्तरं नासत्यदस्रौ नासत्यदस्रौ अर्थात् अश्विनौ अश्विनौ नासे नासिके स्तः। अनन्तरं गन्धः भूमेः गुणः। घ्राणं गन्धग्राही इन्द्रियम् एवं च गन्धजनकम् आहुः इत्यर्थः अस्माभिः ज्ञातव्यः। इद्दः इत्यस्य अर्थः कः अत्र? इद्दः नाम दीप्तः। मुखम् अग्निः इद्दः। इद्दः इत्यस्य अग्निः दीप्तः इत्यर्थः। दीप्तः अग्निः मुखम् इति अत्र अर्थः। अनन्तरं जौरक्षिणी चक्षुरभूत् पतङ्गः पक्ष्माणि विष्णोरहनि उभे च तद्ब्रूविजृम्भः परमेष्टिजिष्ण्याम् आपोस्य तालूरस एव जिह्वा। एतदपि उक्तं मया। द्यौः नाम द्युलोकः इत्यर्थः। अक्षिणी इत्यस्य किम्? अक्षिणी इत्यस्य गोलकम्। अक्षिणी यद्यपि चक्षुरिन्द्रियं वर्तते। चक्षुरिन्द्रियं नाम किम् इति चेत् भवान् एवं प्रदर्श्यते एतदेव चक्षुरिन्द्रियम् इति। न, तथा न। एतत् चक्षुरिन्द्रियस्य गोलकम्। एतद् गोलकम्, एतदपि गोलकम्। आश्रयस्थानं चक्षुरिन्द्रियस्य आश्रयस्थानं किम्? एतत् गोलकम् इत्युच्यते। चक्षुरिन्द्रियं कुत्र वर्तते? द्रष्टुं शक्यते वा? न दृश्यते। इन्द्रियं सर्वदा अतीन्द्रियं भवति। पूर्वमपि मया उक्तम्। इन्द्रियं पुनः अतीन्द्रियं भवति। इन्द्रियं द्रष्टुं केनापि न शक्यते। प्रायः इन्द्रियं तेजोरूपं भवति। अतः अनेन चक्षुषा
घ्राणेन्द्रियं वा रसनेन्द्रियं वा अथवा चक्षुरिन्द्रियं वा द्रष्टुं न शक्यते। तेजोरूपं भवति, कान्तिरूपं भवति। तत् कदाचित् दृश्यते। कदा दृश्यते? रात्रौ यदा रात्रौ यदा निद्रातुं वयं प्रवृत्ताः भवामः, तदानीं पुनः रात्रौ यदा निद्रातुं यदा प्रवृत्तिं कुर्मः, तदानीं किं भवति? आरम्भे यदा चक्षुषोः उन्मीलनं भवति, तदानीं कश्चन आलोकस्य सञ्चारः अन्तः भवति किल। आलोकस्य नाम दीपस्य सञ्चारः अन्तः भवति। अस्माकं चक्षुषोर्मध्ये दीपस्य सञ्चारः भवति, तद् अन्तः एव दृश्यते। तादृश तेजोरूपं भवति इन्द्रियम्। अतः इन्द्रियं यदा चक्षुषाम् उन्मीलनं भवति, तदा इन्द्रियं द्रष्टुं न शक्यते। एतत् किम्? एतत् चक्षुरिन्द्रियस्य गोलकं। गोलकं नाम स्थानं तावदेव। एतत् किं? नासिका, घ्राणेन्द्रियं। घ्राणेन्द्रियम् इति उच्यते। घ्राणेन्द्रियम् इतः आरभ्य एतत् पर्यन्तं कुत्रापि घ्राणेन्द्रियं वर्तते, अस्माकं न ज्ञायते कुत्र वर्तते इति। इदानीं यदि कर्तनं भवति, अत्र एक्सिडेंट अनन्तरं कर्तनं भवति, परन्तु गन्धं जिघ्रातुं शक्यते। गन्धज्ञानम् अस्माकं भवति। एवञ्च अत्र कर्तनं कस्य? नासिका इति यत् बाह्यगोचरः वस्तुविशेषः भवति, एतत् स्थानं भवति। कुत्र वर्तते? घ्राणेन्द्रियं न ज्ञायते, तेजोरूपं भवति तत्। अतः तस्य एवं कर्तनं कर्तुं न शक्यते। कर्तनं कर्तुं न शक्यते। गोलकम्, एतत् गोलकम् इत्युच्यते। घ्राणेन्द्रियस्य गोलकं भवति एतत्। एवञ्च गोलकमध्ये किं भवति? अत्र रन्ध्रद्वयं भवति। एवञ्च नासत्य अश्विनौ देवौ अत्र स्तः, अत्र देवताद्वयं किल। अतः एवञ्च तयोः देवतयोः आश्रयस्थानं भवति एतत्। एवमेव चक्षुरिन्द्रियगोलकं यद्वर्तते, अक्ष्णी इति उच्यते, तत्र द्युलोकः वर्तते इति उच्यते। एवञ्च द्युलोकस्य आश्रयस्थानम् एतद् गोलकं, प्रतिमायाः अक्षस्थानीयगोलकं किं भवति? द्युलोकस्य आश्रयस्थानं भवति। इन्द्रियं न दृश्यते, तदेव अहं पुनः वदामि। पतङ्गः इति वर्तते अत्र। पतङ्गः नाम कः? पतङ्गः नाम सूर्यः इत्यर्थः। मनुष्याणाम् अहनी, देवादीनाम् अहनी इति उभे च विष्णोः पक्ष्माणि। अहनी, मनुष्याणाम् अहनी, देवादीनाम् अहनी इत्युभे च विष्णोः पक्ष्माणि। पक्ष्मं नाम किम्? एतत् पक्ष्मणि, पक्ष्माणि इति उच्यते। ततो जाते, अर्थात् पक्ष्मप्रदेशात् किं देवतानां मनुष्याणां च दिवसः समुत्पन्नः इति अस्माभिः। एवञ्च अहक्कालः कुत्र समाश्रितः? पक्ष्मं, भगवतः पक्ष्मं समाश्रितः अहक्कालः, दिवसकालः तत्र समाश्रितो वर्तते इति ज्ञातव्यम्। परमेष्टिदिष्ट्यं ब्रह्मलोकः, अत्र परमेष्टिदिष्ट्यम् इति वर्तते। परमेष्टिदिष्ट्यं नाम किम् इत्यस्य ब्रह्मलोकः, सत्यलोकः इत्यर्थः। एवं रसः नाम मधुरादिरसः इति
ज्ञातव्यम् एवं ब्रह्माण्डः एवं भवति एवं रूपेण ओवल आकारम् अथवा वृत्ताकारेण ब्रह्माण्डं परिकल्प्य ब्रह्माण्डं पूर्णरूपेण ब्रह्माण्डस्य प्रतिमात्वम् अस्माभिः स्वीकृत्य प्रतिमायाम् अवयवाः सन्ति इति प्रकल्प्य सा च प्रतिमा भगवतः विष्णोः प्रतिमा इति प्रकल्प्य तत्र प्रतिमायां यानि अङ्गानि सन्ति तेषु अङ्गेषु एते लोकाः समाश्रिताः अपि च तादृश भगवदवयवादेव एतेषां लोकानां समुत्पत्तिः इत्यपि अस्माभिः ज्ञातव्यं भवति इति एतत् सर्वं भागवते एतत् अत्यन्तम् अवश्यं ज्ञातव्यं भवति कथा इव न दृश्यते श्रोतुं कदाचित् अस्माकं श्रोतुं क्लिष्टं भवतु परन्तु ध्यानार्थम् एतद् आवश्यकं वर्तते अतः भागवतोक्तं तत्त्वं नाम किम् एतदेव तत्त्वम् एतत् सम्यक् अस्माभिः ज्ञातव्यं भवति हरये नमः हरये नमः